ఓం శ్రీ గురుభ్యో నమ. శ్రీమదధ్యాత్మరామాయణం ఉత్తరకాండ నవమ సర్గ 73 శ్లోకాలు. మహాప్రస్థానం ఇది చివరి సర్గ. ముందుగా అష్టాక్షరి మంత్ర జపం. ఓం రాం శ్రీరామాయ నమ. ఓం రాం శ్రీరామాయ నమ. ఓం రాం శ్రీరామాయ నమ. శ్రీమహాదేవ ఉవాచ. లక్ష్మణంతు పరిత్యజ్య రామో దుఃఖసమన్వితః మంత్రిణో నైగమాంశ్చైవ వసిష్ఠం చేదమబ్రవీత్. అభిషేక్ష్యామి భరతం అధిరాజ్యే మహామతిం అద్య చాహం గమిష్యామి లక్ష్మణస్య పదానుగః. ఏవముక్తే రఘుశ్రేష్ఠే పౌరజానపదాస్తదా ద్రుమా ఇవ ఛిన్నమూలాః దుఃఖార్తాః పతితా భువి. మూర్ఛితో భరతో వాపి శ్రుత్వా రామాభిభాషితం గర్హయామాస రాజ్యం సహ ప్రాహేదం రామసన్నిధౌ. సత్యేన చ శపేనాహం త్వాం వినా దివి వా భువి కాంక్షే రాజ్యం రఘుశ్రేష్ఠ శపే త్వత్పాదయోః ప్రభో. ఇమౌ కుశలవౌ రాజన్ అభిషించస్వ రాఘవ కోశలేషు కుశం వీరం ఉత్తరేషు లవం తథా. గచ్చन्तు దూతాస్త్వరితం శత్రుఘ్నానయనాయ. అస్మాకమేతద్గమనం స్వర్వాసాయ శృణోతు సహ. భరతేనోదితం శ్రుత్వా పతితాస్తాः సమీక్షతం. ప్రజాశ్చ భయ సంవిఘ్నాః రామవిశ్లేషకాతరాः. వసిష్ఠో భగవాన్ రామం ఉవాచ సదయం వచః. పశ్యతాతాదరాత్ సర్వాः పతితా భూతలే ప్రజాः. తాసాం భావానుగం రామ ప్రసాదం కర్తుమర్హసి. శ్రుత్వా వసిష్ఠవచనం తాः సముత్థాప్య పూజ్య చ. సస్నేహో రఘునాథస్థాः కిం కరోమీతి చాబ్రవీత్. తతః ప్రాञ्जलयः ప్రోచుః ప్రజాభక్త్యా రఘుద్వహం. గन्तुमिच्छसि यत्र त्वम् अनुगच्छामहे वयम्. अस्माकमेषा परमा प्रीतिर्धर्मोऽयमक्षयः. तवानुगमने राम हृद्गता नो दृढामतिः. पुत्रदारादिभिः सार्धम् अनुयामोज्य सर्वथा. तपोवनं वा स्वर्गं वा पुरं वा रघुनन्दन. ज्ञात्वा तेषां मनोदार्श्यं कालस्य वचनं तथा. भक्तं पौरजनं चैव बाढमित्याह राघवः. कृत्वैवं निश्चयं रामः तस्मिन्नेवाह निप्रभुः. प्रस्थापयामास च तौ रामभद्रः कुशीलवौ. अष्टौ रथसहस्राणि सहस्रं चैव दन्तिनां. षष्ठिं चाश्वसहस्राणाम् एकैकस्मै ददौ बलं. बहुरत्नौ बहुधनौ हृष्टपुष्टजनावृतौ. अभिवाद्य गतौ रामं कृच्छ्रेण तु कुशीलवौ. शत्रुघ्नानयने दूतान् प्रेषयामास राघवः. ते दूतास्त्वरितं गत्वा शत्रुघ्नायन्यवेदयन्. कालस्यागमनं पश्चात् अत्रिपुत्रस्य चेष्टितं. लक्ष्मणस्य च निर्याणं प्रतिज्ञां राघवस्य च. पुत्राभिषेचनं चैव सर्वं रामचिकीर्षितं. श्रुत्वा तद्दूतवचनं शत्रुघ्नः कुलनाशनं. व्यथितोऽपि धृतिं लब्ध्वा पुत्रावाहूय सत्वरः. अभिषिच्य सुबाहुं वै मधुरायां महाबलः. योपकेतुं च विदिशा नगरे शत्रुसूदनः. अयोध्यां त्वरितं प्रागात् स्वयं रामदिदृक्षया. ददर्श च महात्मानं तेजसा ज्वलनप्रभं. दुकूलयुगसंवीतं ऋषिभिश्चाक्षयैर्वृतम्. अभिवाद्य रमानाथं शत्रुघ्नो रघुपुङ्गवं. प्राञ्जलिर्धर्मसहितं वाक्यं प्राह महामतिः. अभिषिच्य सुतौ तत्र राज्ये राजीवलोचना. तवानुगमने राजन् विद्धि मां कृतनिश्चयम्. त्यक्तुं नार्हसि मां वीर भक्तं तव विशेषतः. शत्रुघ्नस्य दृढां बुद्धिं विज्ञाय रघुनन्दनः. सज्जीभवतु मध्याह्ने भवानित्यब्रवीत्वचः. अथ क्षणात् समुत्पेतुः वानराः कामरूपिणः. वृक्षाश्च राक्षसाश्चैव गोपुच्छाश्च सहस्रशः. ऋषीणां देवतानां च पुत्रा रामस्य निर्गमम्. श्रुत्वा प्रोचु रघुश्रेष्ठं सर्वे वानरराक्षसाः. तवानुगमने विद्धि निश्चितार्थान् हि नः प्रभो. एतस्मिन्नन्तरे रामं सुग्रीवोऽपि महाबलः. यथावदभिवाद्याः राघवं भक्तवत्सलम्. अभिषिच्याङ्गदं राज्ये आगतोऽस्मि महाबलं. तवानुगमने राम विद्धि मां कृतनिश्चयम्. श्रुत्वा तेषां दृढं वाक्यं वृक्षवानररक्षसां. विभीषणमुवाचेदं वचनं मृदुसादरं. धरिष्यति धरा यावत् प्रजास्तावत् प्रसाधि मे. वचनाद्राक्षसं राज्यं शापितोऽसि ममोपरि. न किञ्चिदुत्तरं वाच्यं त्वया मत्कृतकारणात्. एवं विभीषणं तूक्त्वा हनूमन्तमतः ब्रवीत्. मारुते त्वं चिरञ्जीव ममाज्ञां मामृषा कथा कृताः. जाम्बवन्तमथ प्राह तिष्ठत्वं द्वापरान्तरे. मया सार्धं भवेद्युद्धं यत्किञ्चित् कारणान्तरे. ततस्तान् राघवः प्राह वृक्षराक्षसवानरान्. सर्वानेव मया सार्धं प्रयातेति దయాన్విత. ఇక్కడి నుంచి ఉపజాతి ఛందస్సులు.
ततः प्रभाते रघुवंशनाथः विशालवक्षाश्चितकञ्जनेत्रः पुरोधसम्प्राह वसिष्ठमार्यं यान्त्वग्निहोत्राणि पुरो गुरो मे। ततो वसिष्ठोऽपि चकार सर्वं प्रास्थानिकं कर्म महद्विधानात्। क्षौमाम्बरोदर्भपवित्रपाणिः महाप्रयाणाय गृहीतबुद्धिः निष्क्रम्य रामो नगरात् सिताभ्रात्। शशीवया तस्य शिकोटिकान्तिः रामस्य सव्ये सितपद्महस्ता पद्मागता पद्मविशालनेत्रा। पार्श्वेथ दक्षे रुणकञ्जहस्ता श्यामा ययो भूरपि दीप्यमाना। शास्त्राणि शस्त्राणि धनुश्च बाणाः जग्मुः पुरस्तात् धृतविग्रहास्ते। वेदाश्च सर्वे धृतविग्रहाश्च ययुश्च सर्वे मुनयश्च दिव्याः। माता श्रुतीनां प्रणवेन साध्वी ययौ हरिं व्याहृतिभिः समेता। गच्छन्तमेवानुगता जनास्ते सपुत्रदाराः सह बन्धुवर्गैः अनावृतद्वारमिवापवर्गं रामं व्रजन्तं ययुराप्तकामाः। शान्तः परः सानुचरः सभार्यः शत्रुघ्नयुक्तो भरतोऽनुयातः। गच्छन्तमालोक्य रमासमेतं श्रीराघवं पौरजनाः समस्ताः सबालवृद्धाश्च ययुर्द्विजाग्र्याः। सामाच्यवर्गाश्च समन्त्रिणो ययुः सर्वे गता क्षत्रमुखाः प्रहृष्टाः। वैश्याश्च शूद्राश्च तथा परे च सुग्रीवमुख्या हरिपुङ्गवाश्च स्नाता विशुद्धाः शुभशब्दयुक्ताः। न कश्चिदासीद्भवदुःखयुक्तः दीनोऽथवा बाह्यसुखेषु सक्तः। आनन्दरूपानुगता विरक्ता ययुश्च रामं पशुभृत्यवर्गैः। भूतान्यदृश्यानि च यानि तत्र ये प्राणिनस्थावरजङ्गमाश्च साक्षात् परात्मानमनन्तशक्तिं जग्मुर्विरक्ताः परमेकमीशम्। नासीदयोध्या नगरे तु जन्तुः कश्चित् तदा राममनानयातः। शून्यं बभूवाखिलमेव तत्र परं गते राजनि रामचन्द्रे। ततोऽतिदूरं नगरात् स गत्वा दृष्ट्वा नदीं तां हरिनेत्रजातां। ननन्दरामस्मृतपावनोतो ददर्श चाशेषमिदं हृदिस्थम्। अधागतस्तत्र पितामहो महान् देवाश्च सर्वे ऋषयश्च सिद्धाः। विमानकोटिभिरपारपारं समावृतं खं स्वरसेविताभिः। रविप्रकाशाभिरभिस्फुरत्वं ज्योतिर्मयं तत्र नभो बभूव। स्वयं प्रकाशैर्महतां महद्भिः समावृतं पुण्यकृतं वरिष्ठैः। ववुश्च वाताश्च सुगन्धवन्तः ववर्षवृष्टिकुसुमावलीनाम्। उपस्थिते देवमृदङ्गनादे गायत्सु विद्याधरकिन्नरेषु। रामस्तु पद्भ्यां सरयूजलं सकृत् स्पृष्ट्वा परिक्रामदनन्तशक्तिः। ब्रह्मा तदा प्राह कृताञ्जलिस्त्वं रामं परात्मन् परमेश्वरस्त्वं। विष्णुः सदानन्दमयोऽपि पूर्णः जानासि तत्त्वं निजमैशमेकं। तथापि दासस्य ममाखिलेशः कृतं वचो भक्तपरोऽसि विद्वन्। त्वं भ्रातृभिर्वैष्णवमेकमाद्यं प्रविश्य देहं परिपाहि देवान्। यद्वा परो वा यदि रोचते तं प्रविश्य देहं परिपाहि नस्त्वं। त्वमेव देवाधिपतिश्च विष्णुः जानन्ति न त्वां पुरुषा विना मां। सहस्रकृत्वस्तु नमो नमस्ते प्रसीद देवेश पुनर्नमस्ते। पितामह प्रार्थनया स रामः पश्यत्सु देवेषु महाप्रकाशः। मुष्णोश्च चक्षुंषि दिवौकसां तदा बभूव चक्रादियुतश्चतुर्भुजः। शेषो बभूवेश्वरतल्पभूतः सौमित्रिरच्युतभोगधारी। बभूवतुश्चक्रधरौ च दिव्यौ कैकेयीसूनुर्लवणान्तकश्च। सीता च लक्ष्मीरभवत्पुरेव रामो हि विष्णुः पुरुषः पुराणः। सहानुजः पूर्वशरीरकेण बभूव तेजोमय दिव्यमूर्तिः। विष्णुं समासाद्य सुरेन्द्रमुख्याः देवाश्च सिद्धा मुनयश्च यक्षाः। पितामहाद्याः परेशं स्तवैर्गृणन्तः परिपूजयन्तः। आनन्दसम्प्लावितपूर्णचित्ताः बभूविरे प्राप्तमनोरथास्ते। तदाह विष्णुर्द्रुहिणं महात्मा एते हि भक्ता मयि चानुरक्ताः। यान्तं दिवं मामनुयान्ति सर्वे तिर्यक्शरीरा अपि पुण्ययुक्ताः। वैकुण्ठसाम्यं परमं प्रयान्तु समाविशस्वासु ममाज्ञया त्वं। श्रुत्वा हरेर्वाक्यमथा ब्रवीत्कः सान्तानिकान्यां तु विचित्रभोगान्। लोकान्मदीयोपरि दीप्यमानां त्वद्भावयुक्ताः कृतपुण्यपुञ्जाः। ये चापि ते रामपवित्रनाम गृह्णन्ति मर्त्यालयकाल एव। अज्ञानतो वापि भजन्तु लोकान् तानेव योगैरभिचाधिगम्यान्। ततोऽधिहृष्टा हरिराक्षसाद्याः स्पृष्ट्वा जलं त्यक्तकरे वरास्ते। प्रपेदिरे प्राक्तनमेव रूपं
यदंशजा वृक्षहरीश्वरास्ते प्रभाकरं प्राप हरिप्रवीरः सुग्रीव आदित्य च वीर्यवत्वात् ततो विमग्नाः सरयूजलेषु नरः परित्यज्य मनुष्यदेहम् आरुह्य दिव्याभरणाविमानं प्रापुश्चते सान्तनिकाख्यलोकान् तिर्यक्प्रजाता अभिरामदुष्टाः जलं प्रविष्टाः दिवमेव जाताः दिदृक्षवो जानपदाश्च लोकाः रामं समालोक्य विमुक्तसङ्गाः स्मृत्वा हरिं लोकगुरुं परेशं स्पृष्ट्वा जलं स्वर्गमवापुरञ्जः एतावदेवोत्तरमाह शम्भुः श्रीरामचन्द्रस्य कथावशेषं यः पादमप्यत्र पठेत् स पापात् विमुच्यते जन्मसहस्रजातात् दिने दिने पापजयं प्रकुर्वन् पठेन्नरश्लोकमपीह भक्त्या विमुक्तसर्वाखजयः प्रयाति रामस्य सालोक्यमनन्यलभ्यम् आख्यानमेतद्रघुनायकस्य कृतं पुरा राघवचोदितेन महेश्वरेणाप्तभविष्यदर्थं श्रुत्वा तु रामः परितोषमेति रामायणं काव्यमनन्तपुण्यं श्रीशङ्करेणाभीतं भवान्यै भक्त्या पठेद्य शृणुयात् स पापैः विमुच्यते जन्मशतोद्भवैश्च अध्यात्मरामं पठतश्च नित्यं श्रोतुश्च भक्त्या लिखितुश्च रामः अतिप्रसन्नश्च सदा समीपे सीतासमेत श्रियमातनोति रामायणं जनमनोहरमादिकाव्यं ब्रह्मादिभिः सर्वरैरपि संस्तुतं च श्रद्धान्वितः पठति यः शृणुयात् नित्यं विष्णोः प्रयाति सदनं सविशुद्धदेहः। ఈ చివరి శ్లోకం 73. రామాయణం జనమనోహరమాదికావ్యం బ్రహ్మాదిభిः స్వరవరైరపి సంస్తుతం చ శ్రద్ధాన్వితः పఠతి యः శృణుయాత్ నిత్యం విష్ణోः ప్రయాతి సదనం సవిశుద్ధదేహः. ఇది శ్రీమదధ్యాత్మరామాయणे उमामहेश्वरसंवादे उत्तरकाण्डे 9मः सर्गः समाप्तमिदम् उत्तरकाण्डं सर्वेभ्यः हनुमत्समेत श्री सीतारामलक्ष्मणभरतशत्रुघ्नदेवानां दिव्यानुग्रहप्राप्तिरस्तु। पुनर्मिलामः एतत् अन्तिमसर्गस्य 9मः सर्गस्य प्रवचनकार्यक्रमे। शुभं भवतु सर्वेभ्यः।